मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। गतपाठे विशेषेण अन्योन्याश्रयस्य विषये उक्तम्। तत्र त्रीणि सूत्राणि वर्तन्ते। उपदेशे अजनुनासिक इति एकम् इत्संज्ञा विधायकं सूत्रम्। लण् इत्यस्मिन् सूत्रे अकारस्य इत्संज्ञा अस्ति। केन सूत्रेण इति चेत् उपदेशे अजनुनासिक इत्यनेन सूत्रेण। ततः द्वितीयं सूत्रं हलन्त्यम् इति। अन्त्यवर्णस्य अ इ उण् नकारस्य ऋ लृक् ककारस्य इत्येवम् अन्त्यवर्णस्य इत्संज्ञा हलन्त्यम् इति सूत्रेण लभ्यते। इत्संज्ञायां प्राप्तायां प्रत्याहाराः कर्तुं शक्यन्ते। प्रत्य अण अक हल अच इत्यादयः प्रत्याहाराः। प्रत्याहाराः केन सूत्रेण क्रियन्ते इति चेत् आदिरन्त्येन सहेता इति तृतीयं सूत्रम्। किन्तु अत्र कश्चन क्लेशः समुत्पन्नः। अन्योन्याश्रयः इति ह्यः उक्तम्। अन्योन्याश्रयस्य अवगमनार्थं कथं चिन्तनीयम्? अस्माभिः यन्त्रमिव चिन्तनीयम्। यदि एकं यन्त्रमस्ति तर्हि तत् कथं चिन्तयति? हलन्त्यम् इति यदा किमपि प्राप्यते पदस्य कः अर्थः इति पृच्छति। हल् पदस्य कः अर्थः, अन्त्यपदस्य कः अर्थः? हल् पदस्य अवगमनार्थं किमपेक्षितं? हल् इति कश्चन प्रत्याहारः। प्रत्याहाराः केन सूत्रेण प्राप्यन्ते? आदिरन्त्येन सहेता इति सूत्रेण। अतः हल् पदस्य कः अर्थः इति ज्ञातुम् आदिरन्त्येन सहेता इति सूत्रस्य अवगमनं भवेत्। किन्तु यदा यन्त्रम् आदिरन्त्येन सहेता इति सूत्रं पठति तदा इत् इति पदं वर्तते। इत् इति संज्ञा, व्याकरणशास्त्रे काचित् संज्ञा इत् इति। संज्ञायाः कः अर्थः इति सूत्रेणेव वक्तव्यं भवति। अतः केन सूत्रेण इत् पदस्य अर्थः प्राप्यते इति यदि प्रश्नः, तर्हि हलन्त्यम् इति सूत्रेण इत्येव उत्तरम्। अतः हलन्त्यम् इति सूत्रस्य अर्थम् अवगन्तुम् आदिरन्त्येन सहेता इति सूत्रस्य अर्थः अवगन्तव्यः। यतः हल् इति काचित् संज्ञा। संज्ञा इति कारणात् संज्ञायाः अर्थः सूत्रेणैव लभ्यते। लोकप्रसिद्धसंज्ञा नास्ति इयम्। अतः सूत्रेण एव अर्थः वक्तव्यः भवति। केन सूत्रेण अर्थः प्राप्यते? आदिरन्त्येन सहेता इति सूत्रेण। किन्तु तस्मिन् सूत्रे अपि एकं संज्ञापदमस्ति। किं तत्? इता। इत् इति काचित् संज्ञा। तस्याः संज्ञायाः कः अर्थः? तत्तु हलन्त्यम् इति सूत्रेण उच्यते। अतः कस्यापि सूत्रस्य अवगमनं न भवति यन्त्रस्य। अस्माकं तु पूर्वमुक्तमस्ति अतः वयं जानीमः। किन्तु यन्त्रं यद्यस्ति तर्हि तत् अग्रे कार्यं कर्तुं न शक्नोति। यतः अत्र सूत्रार्थः एव न ज्ञायते। एवञ्च अन्योन्याश्रयः इति कश्चन दोषः प्राप्तः। तत्परिहारार्थं किं कृतम्? आवृत्तिः कृता सूत्रस्य। हलन्त्यम् इति सूत्रमस्ति, तस्य आवृत्तिः द्विः उच्चारणं कृतम्। द्विः उच्चार्य किं कृतं? प्रथमस्य सूत्रस्य कश्चन अर्थः उक्तः, द्वितीयस्य सूत्रस्य कश्चन अर्थः उक्तः। एवं कृत्वा तत्र अन्योन्याश्रयदोषः परिहृतः।
इदानीं किं कुर्मः? सिद्धान्तकौमुदीं पश्यामः। सिद्धान्तकौमुद्यां विद्यमानवाक्यानि अवगन्तुम् एते विषयाः अपेक्षिताः आसन्। इदानीं कौमुदीं पश्यामश्चेत् तत्रत्य वाक्यानि अवगन्तुं शक्नुमः। सिद्धान्तकौमुद्याम् आदौ अस्माभिः दृष्टम् अ ईवुन् ऋलृक् एवोङ् ऐ औच् इत्येवं माहेश्वरसूत्राणि पठितानि। इति माहेश्वराणि सूत्राणि अणादिसंज्ञार्थानि, अणादयः प्रत्याहाराः, अणादिप्रत्याहारनिर्माणं माहेश्वरसूत्राणां प्रयोजनम् इत्युक्तम्। येषाम् अन्त्याः इतः, माहेश्वरसूत्राणाम् अन्त्याः, अन्ते विद्यमानाः वर्णाः इतः इत्संज्ञां प्राप्नुवन्ति। केन सूत्रेण इत्यपि अस्माभिः चर्चितमस्ति। लण् सूत्रे अकारश्च, लण् सूत्रे यः अकारः सः अपि इत्। तस्य अकारस्य इत्संज्ञा केन इत्यपि उक्तं गतपाठे उपदेशे अजनुनासिक इत् इति सूत्रेण। हकारादिषु अकारः उच्चारणार्थः। हयवरट् लण् इत्यत्र तु इत्संज्ञास्ति, न्यामगणनम् इत्येवम् अन्यत्र विद्यमानः अकारः उच्चारणार्थः, उच्चारणमेव प्रयोजनम्। तदर्थं सूत्रं नास्ति, उच्चारणार्थः इति वक्तुं सूत्रं नास्ति। एवञ्च माहेश्वरसूत्राणां विषये विवरणं दत्तम्। अग्रिमसूत्रमस्ति हलन्त्यम् इति। हल् इति सूत्रे अन्त्यम् इत् स्यात् इति सूत्रस्य अर्थः। अत्र संख्या लिखिता अस्ति 133 प्रथमाध्याये तृतीयपादे तृतीयं सूत्रम् इत्यर्थः। अत्र 1 इति लिखितमस्ति। एषा कौमुदी संख्या, सिद्धान्तकौमुद्यां हलन्त्यम् इति प्रथमं सूत्रम्। अष्टाध्याय्यां प्रथमसूत्रं न, किन्तु सिद्धान्तकौमुद्यां प्रथमं सूत्रम्, अतः 1 इति दत्तमस्ति। एवं सर्वेषामपि सूत्राणां सिद्धान्तकौमुदी संख्या अपि वर्तते। अतः यदि अष्टाध्यायी पुस्तकानि पश्यन्ति तत्र कदाचित् सिद्धान्तकौमुदी संख्या अपि उल्लिखिता भवति। उदाहरणार्थं एषा अष्टाध्यायी अस्ति। सवार्तिकगणाष्टाध्यायी सूत्रपाठः इति उपरि अष्टाध्यायी सूत्रपाठः वर्तते। अत्र पश्यन्तु। आदिरन्त्येन सहेत इति सूत्रम् अस्माभिः गतपाठे दृष्टम्। इदं सूत्रं कुत्र अस्ति? अष्टाध्याय्याम् 71 अत्र उपरि अध्यायसंख्या पादसंख्या वर्तते। प्रथमाध्याये प्रथमपादे 71 71तमं सूत्रम्। आदिरन्त्येन सहेत। ततः परं पुनः संख्या वर्तते। इदं किम् इति चेत् सिद्धान्तकौमुदी संख्या। सिद्धान्तकौमुद्याम् आदिरन्त्येन सहेत इति द्वितीयं सूत्रम्। अतः अत्र संख्या दत्ता अस्ति। एवं पूर्वतनसूत्रं पश्यामश्चेत् 15 इति वर्तते। अर्थात् सिद्धान्तकौमुद्याम् एतस्य स्थानं 15 सूत्रम् इत्यर्थः। एवं सर्वत्रापि सिद्धान्तकौमुदी संख्या अपि लिखिता अस्ति। अस्तु, इदानीं हल् इति सूत्रे अन्त्यमित् स्यात्।
हल् इति सूत्रं, हल् इति सूत्रं कुत्र वर्तते? माहेश्वरसूत्रे अन्तिमं सूत्रम्। हल् इति यत् सूत्रमस्ति तस्मिन् सूत्रे अन्त्यम्, अन्त्यः वर्णः कः? लकारः, सः इत्संज्ञां प्राप्नोति इत्यर्थः। अयं हलन्त्यम् इति प्रथमसूत्रस्य अर्थः। पुनः हलन्त्यम् इति अस्ति उत्तरत्र। प्रथमसूत्रस्य अर्थः अयं, हल् इति सूत्रे अन्त्यम्, अन्त्यः वर्णः इति स्यात्। इदानीं किं कर्तुं शक्यते? आदिरन्त्येन सहेता इति सूत्रेण हल् इति प्रत्याहारः निर्मातुं शक्यते। अतः द्वितीयं सूत्रं पठितम् आदिरन्त्येन सहेता। ह्यः मया उक्तं हलन्त्यम् इति प्रथमसूत्रे एकमेव पदम्, अर्थात् अत्र समासः वर्तते। हलि अन्त्यम् इत्यपि विग्रहः शक्यते, अथवा हलः अन्त्यम् इत्यपि विग्रहः शक्यते। ह्यः मया हलः अन्त्यम् इत्युक्तं। तत्तु सिद्धान्तकौमुद्याः उपरि प्रौढमनोरमा इति भट्टोजिदीक्षितानामेव ग्रन्थः अस्ति। तत्र चर्चा कृता अस्ति कथं विग्रहवाक्यं करणीयम् इति विषये। षष्ठी तत्पुरुषसमासः इति स्वीकृतम्। अतः षष्ठी तत्पुरुषः इत्यस्य कः अर्थः इति इदानीं चिन्ता मास्तु, किन्तु हलः अन्त्यम् इति वक्तुं शक्यते। ततः द्वितीयं सूत्रम् आदिरन्त्येन सहेता इति। आदिरन्त्येन सहेता इति सूत्रे चत्वारि पदानि वर्तन्ते। आदिः, अन्त्येन, सह, इता। एवञ्च कथम् अर्थः वक्तव्यः? तृतीया विभक्त्यन्तपदद्वयमस्ति, अन्त्येन पुनः इता। अतः अन्त्येन इता सह आदिः, अन्त्येन इता सह आदिः। यानि पदानि सूत्रे न सन्ति किन्तु अपेक्षितानि, तानि पदानि अन्यस्मात् सूत्रात् अनुवर्तन्ते इति गतपाठे उक्तम्। अत्रापि स्वम् इति पदम् अन्यस्मात् सूत्रात् अनुवृत्तम् अस्ति। अत्र पश्यन्तु, अष्टाध्यायी अस्ति। आदिरन्त्येन सहेता इति सूत्रम् अत्र वर्तते। स्वम् इति पदं कुत्र अस्ति? अस्मिन् सूत्रे अस्ति। स्वं रूपं शब्दस्य अशब्दसंज्ञा इत्यस्मिन् सूत्रे स्वम् इति पदं वर्तते। अस्मात् सूत्रात् स्वम् इति पदम् अनुवृत्तम् अस्ति, अत्र स्वीक्रियते। अतः आदिः, अन्त्येन, सह, इता चत्वारि पदानि अत्र सन्ति। स्वम् इति पदं पूर्वस्मात् सूत्रात् स्वीकृतं वर्तते। माहेश्वरसूत्रे आ, इ, उ, ऋ अक्षराणि किमर्थं न उद्धृतम् इति कश्चन प्रश्नः अस्ति। प्रश्नस्य उत्तरम् अग्रे लभ्यते, अतः सद्यः चिन्ता मास्तु। एवञ्च स्वम् इति पदम् आदिरन्त्येन सहेता इत्येतत् सूत्रं प्रति अनुवर्तते। किन्तु स्वम् इति पदमस्ति अस्मिन् सूत्रे, आदिरन्त्येन सहेता इत्यस्मिन् सूत्रे स्वस्य इति षष्ठी विभक्त्यन्तं रूपं स्वीक्रियते। अनुवृत्तिः स्वम् इत्यस्य वर्तते, किन्तु विभक्तेः विपरिणामः, विभक्तेः परिवर्तनं कृतमस्ति। तथा कर्तुम् अवकाशः वर्तते। सूत्रस्य यतः अनुवृत्तिः अपेक्षिता,
किन्तु पदस्य अन्या कापि विभक्तिः भवति। अतः सूत्रस्य अर्थम् अवगन्तुं निश्चेतुं या विभक्तिः अपेक्षिता सा विभक्तिः स्वीक्रियते। एवमेव अत्रापि स्वम् इति पदम् अनुवृत्तमस्ति, किन्तु स्वस्य इति षष्ठी विभक्तिः स्वीक्रियते। एवञ्च पुनः सूत्रं प्रति गच्छामः चेत् अन्त्येन इता सह आदिः स्वस्य एतावन्ति पदानि लब्धानि। अन्त्येन इता सह आदिः स्वस्य, स्वस्य किं संज्ञा। संज्ञा इति कथं प्राप्तम्? अष्टाध्याय्याम् इदं संज्ञा प्रकरणमस्ति। संज्ञा प्रकरणे आदिरन्त्येन सहेता इति सूत्रं पठितम्, अतः संज्ञा इति स्वीक्रियते। अतः एवञ्च किं जातम्? अन्त्येन इता सह आदिः स्वस्य संज्ञा। पुनः उदाहरणं पश्यामश्चेत् अ इ उण् इत्यस्ति। अण् इति प्रत्याहारः। अन्त्येन इता, अन्त्यः इत नकारः, अन्त्येन इता सह आदिः, आदिः अकारः, अन्त्येन इता सह आदिः संज्ञा। कस्य संज्ञा? स्वस्य संज्ञा इति प्राप्तम्। स्वस्य नाम कस्य? स्वम् इति सर्वनाम, तस्य इत्युक्ते कस्य इति प्रश्नः भवति। एवमेव स्वस्य इत्यनेन कस्य ग्रहणम् इति चेत् आदेः ग्रहणम्। अतः स्वस्य नाम आदेः। एवञ्च पुनः कः अर्थः? अन्त्येन इता, अस्मिन् उदाहरणे अन्त्यः इति नकारः, अन्त्येन इता सह आदिः, आदिः कः? अकारः, अन्त्येन इता सह आदिः अण् इति कस्य संज्ञा? आदेः, स्वस्य इत्यस्य आदेः इत्यर्थः, आदेः संज्ञा। एवञ्च एतावता किं प्राप्तम्? अण् इति अकारस्य संज्ञा इत्यर्थः प्राप्तः। अन्त्येन इता सह आदिः अण् इत्येतत् स्वस्य संज्ञा, आदेः संज्ञा इत्यर्थः प्राप्तः। इदानीं प्रश्नः भवति, अकारः इति वक्तुम् अण् इति पाणिनिना उक्तं वा? एकः वर्णः, अकारः एकः वर्णः, एकस्य वर्णस्य कथनार्थम् अण् इति वर्णद्वयम् उच्चार्यते चेत् तत्तु महान् दोषः व्याकरणे। यतः व्याकरणे लाघवं, लघुत्वम्, अल्पैः अक्षरैः वक्तव्यं सर्वं, बहूनि अक्षराणि न प्रयोक्तव्यानि। इदानीं सूत्रस्य अर्थः कः प्राप्तः? अण् इत्येतत् अकारस्य आदेः संज्ञा इत्यर्थः प्राप्तः। केवलम् अकारस्य कथनार्थम् अकारः इति वक्तुम् अण् इति एकं पदं प्रयुज्यते चेत् अयं कश्चन व्याकरणे महान् दोषः, गौरवं जातम्। अतः किमुच्यते? एतावदेव वक्तुं पाणिनिना अण् इति न उक्तं। तर्हि किम्? आदिः वर्तते, अन्त्यं वर्तते चेत् अन्त्येन इता सह आदिः इत्युक्तम्। एवञ्च कश्चन अन्त्यवर्णः अस्ति, कश्चन आदिमः वर्णः अस्ति। आदि अन्त्ययोः मध्ये केचन वर्णाः भवेयुः, मध्येपि केचन भवेयुः, अन्यथा आदिः अन्त्यम् इति किमर्थं वक्तव्यम्? आदिः इति उच्यते, अन्त्यम् इति उच्यते चेत् मध्येपि किमपि अस्ति इत्यर्थः लभ्यते। अतः मध्ये विद्यमानानाम् अपि संज्ञा, मध्ये विद्यमानाः इति पदं न अनुवृत्तम्।
किन्तु मध्ये विद्यमानाः इति अर्थः यदि न स्वीक्रियते तर्हि कश्चन दोषः भवति। अत्र केवलम् एकं वर्णं वक्तुम् अण् इति प्रयुक्तम् इति अर्थः वक्तव्यः भवति। अतः तथा कर्तुं न शक्यते इति कारणात् किं स्वीक्रियते, मध्ये विद्यमानाः इत्यपि स्वीक्रियते। आदिः भवति अन्त्यम् अस्ति चेत् मध्येपि किमपि भवत्येव। अतः मध्ये विद्यमानानाम् अपि संज्ञा। इदानीं पुनः सूत्रस्य अर्थं पश्यामश्चेत् अन्त्येन इता सह आदिः, अन्त्यः इत् नकारः, अन्त्येन इता सह आदिः अर्थात् अण् इत्येतत् मध्यगानाम् अकार नकारयोः मध्ये विद्यमानानाम्, अस्मिन् उदाहरणे इकारः उकारश्च, पुनः स्वस्य अर्थात् आदेः, अकारस्य च संज्ञा, एवञ्च अण् इत्येतत् अ इ उ त्रयाणां वर्णानां संज्ञा इति अर्थः प्राप्यते। अस्तु, इदानीं सूत्रस्य वृत्तिं पश्यामः। वृत्तिः नाम सूत्रस्य विवरणं यदस्ति तस्य वृत्तिः इति नाम आदिरन्त्येन सहेता, अन्त्येन अत्र अन्त्येन इता, अन्त्येनेता इति सन्धिः, अन्त्येन इता सहितः आदिः। उदाहरणे अण् इति अन्त्येन इता सहितः आदिः। मध्य इत्यस्ति अग्रिमपृष्ठे अवशिष्टं वर्तते। मध्यगानां स्वस्य च संज्ञा स्यात्। अन्त्येन इता सहितः आदिः मध्यगानां स्वस्य च संज्ञा स्यात् इति सूत्रस्य वृत्तिः। स्वस्य इति पदं कथं प्राप्तम्? अनुवृत्त्या प्राप्तम्। मध्यगानाम् इति पदं कथं प्राप्तम्? यदि मध्यगाः इति न स्वीक्रियन्ते तर्हि प्रत्याहारनिर्माणमेव व्यर्थं स्यात्। अतः मध्यगानाम् इति पदम् अत्र स्वीकृतमस्ति, अनुवृत्तिस्तु नास्ति। एवं सूत्रस्य अर्थः लब्धः। इति हल् संज्ञायाम्। एवं च इदानीं किं जातं? हल् इति प्रत्याहारः निर्मितः। हलन्त्यम् इति प्रथमसूत्रेण लकारस्य इत्संज्ञा दत्ता। आदिरन्त्येन सहेता इति अग्रिमेण सूत्रेण लकारम् इत्संज्ञकलकारम् आश्रित्य हल् इति प्रत्याहारः कृतः। इदानीं हल् इत्यस्य कः अर्थः? हकारादारभ्य लकारपर्यन्तम् ये वर्णाः वर्तन्ते, अर्थात् सर्वाणि व्यञ्जनानि, तेषां ग्रहणं भवति। अत्र one more example इति दत्तमस्ति। प्रत्याहारस्य उदाहरणानि मया पूर्वं दत्तानि आसन्। एच् इति प्रत्याहारः चेत् माहेश्वरसूत्रं कथमस्ति? ए ओङ्। ऐ औच्। इति माहेश्वरसूत्राणि ए ओङ् ऐ औच् इत्येवं सूत्रद्वयमस्ति। इदानीं पुनः अन्वयं कुर्मः सूत्रस्य। अन्त्येन इता, अन्त्यः इत् कः? चकारः। अत्र प्रत्याहारं पश्यन्तु, चकारः। अन्त्येन इता सह आदिः एच् इति।
अन्त्येन इता सह आदिः एच् इति अन्त्येन इता सहितः आदिः मध्यगानां मध्ये के वर्णाः वर्तन्ते एकार एकारः चकारः अनयोः मध्ये के वर्णाः सन्ति ओ ऐ औ ङकारः अपि अस्ति किन्तु तस्य इत्संज्ञा अस्ति इत्संज्ञायुक्तस्य ग्रहणं न भवति प्रत्याहारे तद्विषये अग्रे वदन्ति अस्मिन्नेव ग्रन्थे अतः इदानीं तद्विषये न वदामि एवञ्च मध्ये के वर्णाः वर्तन्ते ओ ऐ औ मध्यगानाम् अन्त्येन इता सहितः आदिः एच् इत्येतत् मध्यगानां मध्ये विद्यमानाः ओ ऐ औ स्वस्य अर्थात् आदेः आदेः च संज्ञा अर्थात एच् इत्येतत् ए ओ ऐ औ चतुर्णां वर्णानां संज्ञा इति आदिरन्त्येन सहेता इत्यनेन सूत्रेण प्राप्यते। स्वस्य इति पदस्य विषये प्रश्नः अस्ति। अन्त्येन इता सहितः आदिः अर्थात एच् इति कस्य संज्ञा इति वक्तव्यम्। अन्त्येन इता सहितः आदिः संज्ञा स्वस्य इति पदं किमर्थम् अनुवृत्तम् इति प्रश्नः। स्वस्य इति पदं मास्तु सूत्रस्य अर्थः लभ्यते उत न इति कश्चन प्रश्नः। अस्तु स्वस्य इति पदं निवारयामि। इदानीं सूत्रस्य अर्थः कथं वदन्ति अन्त्येन इता सहितः आदिः अर्थात् अस्मिन् उदाहरणे एच् इति संज्ञा स्यात्। कस्य संज्ञा भवति मध्यगानाम् इति वक्तुं शक्यते। आदिः इति पदमस्ति अन्त्यम् इति पदमस्ति अतः मध्ये विद्यमानानां संज्ञा इति वक्तुं शक्यते। किन्तु आदेः संज्ञा इति अर्थः कथं प्राप्यते स्वस्य इति पदम् अस्ति चेत् सः अर्थः प्राप्यते। स्वस्य इति पदं नास्ति तर्हि आदेः अपि ग्रहणम् इति अर्थः न प्राप्यते केवलं मध्ये विद्यमानानाम् इत्येव अर्थः स्यात्। अतः स्वस्य इति पदम् अपेक्षितं भवति। यदि आदेः एव ग्रहणं भवति तर्हि इन् उन् इत्येतयोः सिद्धिः कथम्। आदेः एव ग्रहणं न भवति इति खलु उक्तम्। यदि आदेः एव ग्रहणं केवलम् आदेः ग्रहणं चेत् प्रत्याहारनिर्माणं व्यर्थमेव। एकस्य वर्णस्य ग्रहणं भवति। हल् इत्युक्ते हकारः अण् इत्युक्ते अकारः इत्येवम् अर्थः स्यात्। तथा चेत् प्रत्याहारनिर्माणं किमर्थं कस्यापि ग्रहणमेव न भवति। अतः मध्ये विद्यमानानां ग्रहणम् अपेक्षितमेव अन्यथा अण् अच् इति कथनं व्यर्थम्। अतः केवलम् आदेः ग्रहणं न भवति। तथा चेत् सूत्रमेव व्यर्थं स्यात्। अतः मध्यगानाम् इति अर्थः वक्तव्यः एव। हलन्त्यम् इति द्विवारं प्रयुक्तम् अनयोः द्वयोः अपि वृत्तिः समाना वा समाना नास्ति। इदानीमेव एकस्य सूत्रस्य वृत्तिः अस्माभिः दृष्टा द्वितीयसूत्रस्य वृत्तिः अत्र अस्ति इतः परम् अस्ति। आदिः एवम् अन्यः कश्चन प्रश्नः इण् इत्यत्र इण् इति कश्चन प्रत्याहारः अस्ति। कथं वर्तते माहेश्वरसूत्रम् अ इ उण् इति वर्तते। अ इ उण् इदानीं प्रश्नः कः इण् अन्त्येन इता सहितः आदिः इत्युक्तं किन्तु इकारः आदौ नास्ति खलु।
द्वितीयः वर्णः इकारः, अतः अन्त्येन इता सहितः आदिः इत्युक्ते इण् प्रत्याहारः निर्मातुं न शक्यते इति प्रश्नः कृतः। किन्तु आदिः अन्त्यः इति पदं समुदायम् अवलम्ब्य माहेश्वरसूत्रस्य आदिमः वर्णः इति सूत्रे न उक्तम्। तथा उक्तं चेत् प्रश्नः समीचीनः। माहेश्वरसूत्रेषु आदिमवर्णेन प्रत्याहारः कर्तव्यः इति सूत्रं नास्ति। कश्चन अन्त्यः वर्णः भवेत्, कश्चन आदिमः वर्णः भवेत्। इण् प्रत्याहारे इ उ ऋ लृ इति समुदायः चेत् अस्मिन् समुदाये इकारः एव आदिः, अकारः आदिर्न। अण् अ इ उ त्रयाणां वर्णानां समुदायश्चेत् अकारः आदिः। इ उ ऋ लृ इ उ ऋ लृ इति एतेषां वर्णानां समुदायः यदि स्वीक्रियते तर्हि इकारः एव आदिः। अतः यं समुदायं स्वीकुर्मः तदवलम्ब्य कः आदिः कः अन्त्यः इति निर्णयः। माहेश्वरसूत्रस्य प्रथमः वर्णः इति सूत्रस्य अर्थः नास्ति। अस्तु। Adi means the first varna in the pratyahara. Satyam. Pratyaharasya prathamah varnah tadeva. Samudayasya adihi saha. Maheshwara sutrasya adihi iti arthah na. आदिपदेनैव प्रथमवर्णस्य ग्रहणं भवति खलु पुनः स्वस्य इति कुतः कथं ग्रहणं भवति इत्येव मम प्रश्नः। आदिः इति पदेन किमर्थम् आदिः इति पदम् उक्तम्? एच् इति स्वीकुर्वन्ति चेत् अन्त्येन इता चकारेण सहितः आदिः एच् इति। एवञ्च आदिपदस्य अर्थः अत्र अन्वितः। एच् इति वक्तुम् आदिः इति पदम् अपेक्षितम्। अन्त्येन इता चका यन्त्रमिव चिन्तयन्तु तदा ज्ञायते अस्माकम् अर्थावगमः स्यात्, किन्तु पदं नास्ति चेत् अर्थावगमः न भवति। अन्त्येन इता चकारेण सहितः आदिः एच् इति। इदानीम् एच् इति एकं पदं सिद्धम्। एच् पदस्य कः अर्थः इति प्रश्नः। सूत्रे आदिः इति पदमस्ति, अन्त्यम् इति पदमस्ति, अतः मध्ये विद्यमानानां संज्ञा इति वक्तुं शक्यते। यथा अन्त्यस्य संज्ञा न एवम् आदेः अपि संज्ञा न इत्यपि वक्तुं शक्येत। सूत्रेण भ्रमः निवारणीयः, सन्देहः न उत्पादनीयः। स्पष्टतया यद्यपि सूत्रे लघुत्वम् अस्ति तस्य अर्थः बहवः सन्देहाः उत्पादनीयाः इति न। अल्पाक्षरं भवेत् किन्तु असन्दिग्धं भवेत्, सन्देहः न भवेत् सूत्रस्य पठनेन। अयमेव अर्थः इति वक्तुं शक्येत। सूत्रस्य नाम अनुवृत्त्यादि सहित सूत्रस्य। अतः यदि स्वस्य इति पदं न स्वीक्रियते तर्हि सन्देहस्य अवकाशः अस्त्येव। अन्त्येन अन्त्यस्य वर्णस्य यथा ग्रहणं नास्ति एवम् आदेः अपि ग्रहणं मास्तु, केवलं मध्ये विद्यमानानामेव ग्रहणं भवतु इत्यपि प्रश्नः भवितुमर्हति। तदा किं वक्तव्यं? न आदेः अपि ग्रहणं भवति इति वक्तुं कश्चन हेतुः वक्तव्यः एव। यदि स्वस्य इति हेतुं न वदन्ति अन्यं कापि हेतुं भवन्तः वदन्ति। एवञ्च कमपि कारणम् अनुक्त्वा आदेः ग्रहणं भवितुं न अर्हति। अतः स्वस्य इति पदम् एतैः स्वीकृतं। यदि न स्वीकुर्वन्ति अन्यत् किमपि कारणं भवद्भिः वक्तव्यं। किं तत् कारणम् इति प्रश्नः भवति। अस्तु। अतः स्वस्य इति मास्तु इति चेत् तेन विना कथं सिद्ध्यति इत्यपि भवद्भिर्वक्तव्यं भवति। तदा एव सङ्गतिः लभ्यते। अनुवृत्तिः कथं कुतः स्वीक्रियते? अनुवृत्तिः कथम् इति विषये सामान्यतः इदानीं किं
भवति अष्टाध्यायी पुस्तकेषु उल्लिख्यते अस्य पदस्य अनुवृत्तिः वर्तते एतावत् पर्यन्तम् अनुवृत्तिः इति लिखन्ति तदवलम्ब्य अस्माभिः ज्ञातव्यं भवति अथवा एवं व्याख्यानेषु उदाहरणार्थं स्वम् इति पदम् अनुवर्तते इत्युक्तम् अत्र यदि व्याख्यानं पश्यन्ति स्वं रूपम् इति पूर्वसूत्रात् स्वम् इति अनुवर्तते इति लिखितमस्ति एवं व्याख्यानं दृष्ट्वा वा वयं ज्ञातुं शक्नुमः कस्य पदस्य अनुवृत्तिः भवति इति किन्तु पाणिनिना एवमेव कृतं वा इति चेत् न पाणिनेन तत्र अष्टाध्याय्यां यदा पाणिनिना उक्तं तदा स्वरव्यवस्था आसीत् यथा वेदे स्वरः भवति एवम् अष्टाध्याय्यामपि अष्टाध्यायीसूत्रेषु स्वरव्यवस्था आसीत् तत्र स्वरम् अवलम्ब्य अनुवृत्तिः निर्णीयते स्म कस्य यस्य अनुवृत्तिः भवेत् यस्य पदस्य अनुवर्तनं भवेत् तस्य कश्चन स्वरः दत्तः उदाहरणार्थं स्वरितस्वरः स्वरितेन अधिकारः इति एकं सूत्रमस्ति पाणिनेः एवञ्च स्वरितस्वरः अस्ति चेत् तत्पदम् अनुवर्तते इत्येवं निश्चीयते स्म इदानीं तु सस्वरपाठादिकं नास्ति इत्यतः तेन क्रमेण ज्ञातुं न शक्यते अतः ग्रन्थं दृष्ट्वा एव अस्माभिः निर्णेतव्यं कस्य पदस्य कियत्पर्यन्तम् अनुवृत्तिः इति अष्टाध्यायी पुस्तकेषु उल्लिखितं भवति उदाहरणार्थं कैलासाश्रमस्य अष्टाध्यायी वर्तते अष्टाध्यायी तत्र व्याख्या श्रीललितावृत्तिसंवलिता अष्टाध्यायी इति कैलासाश्रम उत्तराञ्चल ततः प्रकाशितं वर्तते तत्र बहु सम्यक् वर्तते कस्य पदस्य कियत्पर्यन्तम् अनुवृत्तिः इति उल्लेखः वर्तते एतादृश अष्टाध्यायीं यदि पश्यामः तदा सुलभं भवति अस्तु इदानीं किं जातम् एतावता हलन्त्यम् इति प्रथमसूत्रं पठितं हल् इति यद् वर्तते माहेश्वरसूत्रे अन्तिमं सूत्रं तस्मिन् सूत्रे विद्यमानस्य लकारस्य इत्संज्ञा इत्युक्तं ततः आदिरन्त्येन सहेता इति सूत्रमाश्रित्य हल् इति प्रत्याहारः निर्मितः इति हल् संज्ञायाम् इति अतः एव लिखितं हल् इति काचित् संज्ञा सिद्धा इदानीं किं कर्तुं शक्यते द्वितीयं सूत्रं हलन्त्यम् इति यत् द्वितीयं सूत्रमस्ति तस्य अर्थः वक्तुं शक्यते अतः पुनः हलन्त्यम् इति लिखितमस्ति इदं द्वितीयं सूत्रम् अस्य सूत्रस्य वृत्तिः का इति चेत् उत्तरत्र वर्तते उपदेशे अन्त्यं हल इत्स्यात् उपदेशः इति कश्चन गणः इति मया उक्तं तस्मिन् गणे माहेश्वरसूत्राणि अपि अन्तर्भवन्ति उपदेशे अन्त्यं हल अन्ते विद्यमानम् इत्यर्थः अन्त्यम् इत्यस्य अन्ते विद्यमानं हल इदानीं हल् पदस्य कः अर्थः हकारादारभ्य लकारपर्यन्तम् ये वर्णाः अर्थात् सर्वाणि व्यञ्जनानि एवञ्च उपदेशे अन्त्यं हल अन्त्यव्यञ्जनस्य किं भवति इत् इति संज्ञा भवति इति हलन्त्यम् इति द्वितीयसूत्रस्य अर्थः एवञ्च वृत्तौ भेदः अस्ति पश्यन्तु पूर्वं हलन्त्यम् इत्यस्य का वृत्तिः लिखिता हलन्त्यम् अत्र वृत्तिः हल् इति सूत्रे अन्त्यम् इत् स्यात् एषा प्रथमसूत्रस्य वृत्तिः हलन्त्यम् इति प्रथमसूत्रं तस्य वृत्तिः हल् इति सूत्रे अन्त्यम् इत् स्यात् इति द्वितीयसूत्रस्य अर्थः कः अत्र वर्तते हलन्त्यम् उपदेशे अन्त्यं हल इत्स्यात् इति द्वितीयहलन्त्यसूत्रस्य अर्थः एवम् अर्थे भेदः वर्तते
अत्र एकं पदं प्रयुक्तम् उपदेशे इति। उपदेशपदस्य अर्थं वयं जानीमः। कौमुद्याम् उच्यते उपदेशो नाम कः इति। उपदेशः आद्योच्चारणम्। आद्याः के? व्याकरणशास्त्रे आद्याः के? पाणिनिः, कात्यायनः, पतञ्जलिः। तेषाम् उच्चारणं। ते हि किम् उक्तं? सूत्राणि उक्तानि, धातवः उक्ताः, प्रत्ययाः उक्ताः, एतानि सर्वाणि उक्तानि। एवम् अन्येपि आगमाः इत्यादि अस्ति, तद्विषये अग्रे पठामः। एते सर्वेपि उपदेशाः। अतः आद्यानां यद् उच्चारणम् अस्ति पाणिन्यादीनां, सः एव उपदेशः इति पदेन कथ्यते। अयं कश्चन गणः। एवञ्च द्वितीयसूत्रेण किं जातं? सर्वेषामपि व्यञ्जनानाम् अन्ते विद्यमानानाम् इत्संज्ञा प्राप्ता। इदानीं किं शक्यते? अन्ये प्रत्याहाराः निर्मातुं शक्यन्ते। अतः उत्तरत्र वदति ततः अण् अच् इत्यादि संज्ञा सिद्धौ। एवञ्च अण् अच् अक् इत्यादयः संज्ञाः इत्यादयः प्रत्याहाराः सिद्ध्यन्ति। इत्येति संज्ञा न प्रत्याहारः। सत्यम्, इत्येति संज्ञा, प्रत्याहारः न। इत्संज्ञामाश्रित्य प्रत्याहारः क्रियते। अस्तु, एतावत् स्पष्टम् इति चिन्तयामि। यदि प्रश्नः अस्ति इदानीं प्रष्टुं शक्नुवन्ति पाठितविषये। अन्यथा अग्रिमसूत्रस्यापि अर्थं पश्यामः। अग्रिमसूत्रस्य पाठः कृतः, अत्र एकवारं पठामि। उपदेशे अच् अनुनासिकः इत्। इदं किमर्थम् उक्तं? लण् इति सूत्रे अकारस्य इत्संज्ञा अस्ति इति उक्तं। केन इत्संज्ञा इति प्रश्ने इदं सूत्रम्। उपदेशे अच् अनुनासिकः इत्। अत्र 4 पदानि वर्तन्ते। उपदेशे इति प्रथमं पदम्, अच् इति द्वितीयं पदम्, अनुनासिकः इति तृतीयं पदम्, इत् इति चतुर्थं पदम्। उपदेशः नाम कः जानन्ति? उपदेशे अनुनासिकः अच्। यः अच् अनुनासिकः, नासिकायाः साहाय्येन उच्चार्यते, सः अनुनासिकः। उदाहरणं मया दर्शितं गतपाठे। लेखने भेदः भवति, एवम् उच्चारणेपि। अयम् अनुनासिकः अकारः अ इति उच्चारणम्, अयं निरनुनासिकः अकारः। अनुनासिकः यः अच्, सर्वेषाम् अपि स्वराणाम् अनुनासिकभेदः वर्तते। अतः अनुनासिकः अच् किं भवति? इत् इति संज्ञां प्राप्नोति। लण् सूत्रे यः अकारः अस्ति, सः अकारः अपि अनुनासिकः अकारः। अतः एवं लेखनीयं, दर्शयितुम्। अयम् अकारः अनुनासिकः अकारः, अतः अस्य अकारस्य इत्संज्ञा लभ्यते अनेन सूत्रेण। वृत्तिः का? उपदेशे अनुनासिकः अनुनासिकः अच् अच् इत्संज्ञः स्यात्। उपदेशे अनुनासिकः अच् इत्संज्ञः स्यात् इति सूत्रस्य वृत्तिः। तदा प्रश्नः भवति, गतपाठे अपि उक्तम्, अनुनासिकः कः इति कथं ज्ञायते? इदानीं तु उच्चारणं न भवति तथा। सूत्राणाम् उच्चारणकाले अथवा धातूनाम् उच्चारणकाले अनुनासिकत्वेन उच्चारणं न क्रियते। पुनः लेखनकालेपि अनुनासिकं न लिखन्ति। उदाहरणार्थं लण् इत्यत्र अनुनासिकलेखनं तु न कुर्वन्ति। अतः कथम् अवगम्यते कः अनुनासिकः कः निरनुनासिकः इति चेत् परम्परया एव ज्ञातव्यम्। अर्थात् तत्र अध्ययन अध्यापनपरम्परया वा अथवा व्याख्यानम् आश्रित्य वा अस्माभिः अवगन्तव्यम्, अन्यः मार्गः नास्ति। अतः एव अग्रिमा पङ्क्तिरस्ति, प्रतिज्ञानुनासिक्याः पाणिनीयाः इति। कः अर्थः? आनुनासिक्यं नाम अनुनासिक
अनुनासिकत्वं प्रतिज्ञानुनासिक्य इत्यस्ति प्रतिज्ञा इत्यस्य अभ्युपगमः इत्यर्थः प्रतिज्ञानुनासिक्याः इति प्रथमं पाणिनीयाः इति पदं पश्यामः पाणिनीयाः इत्यस्य पाणिनिशिष्याः इत्यर्थः अर्थात् तदेव मया उक्तं परम्परा इति गुरुशिष्यपरम्परा पाणिनीयाः पाणिनीयशिष्याः पाणिनीयशिष्याः प्रतिज्ञानुनासिक्याः तेषां विशेषणमस्ति इदं सुन्दरः रामः इति वदामश्चेत् सुन्दरः इति रामस्य विशेषणम् एवं प्रतिज्ञानुनासिक्याः इति पाणिनीयाः इत्यस्य विशेषणम् अतः पाणिनेः शिष्याः कीदृशाः प्रतिज्ञानुनासिक्याः प्रतिज्ञानुनासिक्याः इत्यस्य कः अर्थः तैः क्वचित् स्थानेषु आनुनासिक्यम् अभ्युपगम्यते केषाञ्चन अच्वर्णानाम् आनुनासिक्यं पाणिनिशिष्यैः अभ्युपगम्यते तत्रैव अस्माभिः अपि आनुनासिक्यम् अङ्गीकर्तव्यं यत्र पाणिनिशिष्याः आनुनासिक्यम् अङ्गीकुर्वन्ति तत्रैव अस्माभिः अपि आनुनासिक्यम् अङ्गीकर्तव्यं तत् कथं ज्ञायते इदानीं व्याख्यानादिना ज्ञायते अस्तु प्रतिज्ञानुनासिक्याः इति समस्तं पदमस्ति तस्य विग्रहवाक्यम् अथः वर्तते येषाम् आसक्तिः अस्ति अत्र पश्यन्तु व्याख्याने अस्ति बालमनोरमायां सर्वेषां क्लेशः स्यात् अतः विवरणं न कृतम् अर्थः अत्र लिखितः अग्रे शिष्यपरम्परया इति उक्तम् एवं गुरुशिष्यपरम्परया कः अनुनासिकः कः निरनुनासिकः इति अवगन्तव्यम् apart from lan any other example of anunasika swara in upadesha there are many examples किन्तु इदानीं वदामि चेत् तस्य अवगमनं न स्यात् तद् वक्तुं पुनः विवरणं दातव्यं भवति अतः अग्रे अध्ययनकाले प्राप्यते एव अनुनासिकाः प्राप्यन्ते एव अतः तदानीमेव पश्यामः अभ्युपगम्यते नाम अङ्गीक्रियते आं सत्यम् अङ्गीक्रियते इत्यर्थः बहूनि उदाहरणानि लभ्यन्ते अनुनासिकाकारस्य धातुषु प्रत्ययेषु बहूनि उदाहरणानि लभ्यन्ते उदाहरणम् अग्रे पश्यामः अस्तु एतावान् विषयः ज्ञातः तत्र प्रश्नः वर्तते वा एतावता अस्माभिः किं दृष्टम् इति चेत् माहेश्वरसूत्राणि दृष्टानि माहेश्वरसूत्रस्य किं प्रयोजनम् इति प्रश्नः कृतः प्रत्याहारनिर्माणं प्रयोजनं प्रत्याहारनिर्माणं केन सूत्रेण क्रियते तस्य विवरणं कृतम् आदिरन्त्येन सहेता इति तत्र इत् इति पदमस्ति अतः इत्संज्ञायाः अर्थः वक्तव्यः इत्संज्ञायाः कः अर्थः इति प्रश्ने हलन्त्यम् इति सूत्रमुक्तम् एवं लण् इत्यत्र अकारस्य इत्संज्ञा अस्ति इति उक्तमासीत् तत् केन सूत्रेण इति चेत् तस्य अपि उत्तरम् उक्तम् उपदेशे अदनुनासिकः इति एतावानेव विषयः अत्र पाठितः अत्र अन्यः कश्चन विषयः अस्ति तद् अधिकः प्रश्नः विशेषेण नास्ति वा तर्हि अग्रिमविषयमपि वदामि एवञ्च कश्चन विषयः समाप्तः भवति अत्र विशेषेण प्रश्नः अत्र नास्ति प्रत्याहारेषु इतां न ग्रहणं तदा मया उक्तम् एच् इति प्रत्याहारः कृतः एच् इत्यत्र ए ओङ्
ऐ औच् सूत्रद्वयम् अस्ति एच् इति प्रत्याहारः मध्ये विद्यमानाः इत्यनेन ङकारस्य ग्रहणं न भवति इति मया उक्तं पूर्वं किमर्थम् इति वदिष्यामि इति उक्तमासीत् मध्ये विद्यमानस्य ङकारस्य ग्रहणं न भवति एवम् अन्यत्रापि हल् इति प्रत्याहारं कुर्मः चेत् ह य वरट् टकारः अस्ति लण् नकारः वर्तते एवम् इत्संज्ञकाः वर्णाः मध्ये मध्ये वर्तन्ते तेषां ग्रहणं प्रत्याहारेषु न भवति तदेव अत्र उक्तं प्रत्याहारेषु इताम् इत्संज्ञकानां न ग्रहणं न भवति उदाहरणार्थम् एच् प्रत्याहारे ङकारस्य ग्रहणम् इत्संज्ञकः कः ङकारः तस्य ग्रहणं न भवति किमर्थं न भवति इति प्रश्नः शक्यते भवतु मध्ये अस्ति खलु इति चेत् तथा यदि इत्संज्ञा वर्तते तर्हि केचन प्रयोगाः नाम दोषाः भवन्ति केचन दोषाः भवन्ति मध्ये विद्यमानाः वर्णाः यदि स्वीक्रियन्ते तर्हि केचन दोषाः भवन्ति कः दोषः भवति किमपि उदाहरणं वर्तते वा इति चेत् एकम् उदाहरणम् अत्र दर्शितं किं तदुदाहरणम् उदाहरणम् अस्ति अनुनासिकः इति एकं पदम् इदानीमेव अस्माभिः दृष्टम् अनुनासिकः इति अत्र कः क्लेशः भवति इति चेत् अन्यदेकम् उदाहरणं वदामि आदौ नदी अस्ति यदि सन्धिं कुर्मः तर्हि किं भवति रूपं नद्यस्ति इति नद्यस्ति इति सन्धिः क्रियते चेत् सन्धिविषये अग्रे पठ्यते यदि न जानन्ति चिन्ता मास्तु नदी अस्ति सन्धिं कुर्मश्चेत् नद्यस्ति इति रूपं किं जातम् अत्र ईकारः वर्तते ईकारात् परम् अच् अस्मिन् उदाहरणे अकारः अस्ति किन्तु यः कोऽपि अच् वर्णः भवितुम् अर्हति इकारात् अथवा ईकारात् ह्रस्वः वा दीर्घः वा अस्मिन् उदाहरणे दीर्घः वर्तते एवञ्च इकारात् अच् वर्णः यद्यस्ति तर्हि ईकारस्य स्थाने यकारः आदिश्यते यु ई इत्यस्य स्थाने यु इति आदेशः भवति आदेशः इत्यस्य विषये चिन्ता मास्तु पदस्य यदि अर्थं न जानन्ति त्यजन्तु ईकारः गच्छति तस्य स्थाने यकारः प्रयुज्यते अतः किं कृतम् ईकारं त्यक्त्वा यकारस्य उपयोगः कृतः न द यु नद्यु अस्ति इति अभवत् ईकारः नास्ति यकारः उपयुक्तः अस्तु एवञ्च इकारात् ह्रस्वः वा दीर्घः वा इकारात् अच् वर्णः यदि वर्तते तर्हि इकारस्य स्थाने यकारः भवति नदी अस्ति इति उदाहरणम् अत्र ईकारस्य स्थाने यकारः कृतः अतः नद्यस्ति इति रूपं सिद्धम् इदानीं पश्यन्तु अच् इति प्रत्याहारः वर्तते अत्र मया लिखितम् अच् प्रत्याहारे
मध्ये विद्यमानाः वर्णाः अपि अन्तर्भवन्ति इति स्वीकुर्वन्तु। अर्थात् अ इ उण् नकारः अपि अन्तर्भवति, ऋ लृक् ककारः अन्तर्भवति। एवं मध्ये विद्यमानाः वर्णाः अकार चकारयोः मध्ये विद्यमानाः वर्णाः अच् प्रत्याहारे अन्तर्भवन्ति इति स्वीकुर्वन्तु। इदानीं कः क्लेशः भवति? अनुनासिकः इति उदाहरणमस्ति। अनुनासि इकारः वर्तते, इकारात् परं ककारः अस्ति, अच् प्रत्याहारे मध्ये विद्यमानाः वर्णाः अन्तर्भवन्ति चेत् ककारः अन्तर्भवति। अ इ उण् ऋ लृक् ककारः, ककारः अच् प्रत्याहारे अन्तर्भवति। अतः किं जातम् इदानीम्? इकारात् परम् अच् वर्तते इति अर्थः लब्धः। इकारात् अच् वर्णः वर्तते। यथा नदी अस्ति इत्यस्मिन् उदाहरणे इकारात् अच् वर्णः आसीत्, एवम् अनुनासिकः इत्यस्मिन् उदाहरणे अपि इकारात् अच् वर्णः वर्तते। तदा किं भवेत्? इकारस्य स्थाने यकारादेशः भवेत्। एवञ्च अनुनासिकः इति रूपं न सिद्ध्यति, अन्यत् किमपि रूपं सिद्ध्यति। एतादृशाः बहवः दोषाः भवितुमर्हन्ति। यदि मध्ये विद्यमानाः वर्णाः मध्ये विद्यमानाः इत्यनेन मध्ये विद्यमानाः इत्संज्ञकाः वर्णाः यदि गृह्यन्ते तर्हि बहवः दोषाः भवन्ति। अतः मध्ये विद्यमानाः इत्संज्ञकाः वर्णाः प्रत्याहारेषु न अन्तर्भवन्ति। स्पष्टं? तदेव उक्तं, प्रत्याहारेषु इतां न ग्रहणम्। पुनः एकवारं वदामि। अधः विद्यमानम् उदाहरणं ज्ञातं स्यात्। नदी ईकारः वर्तते, तस्मात् अच् वर्णः अस्ति। ईकारात् अच् वर्णः अस्ति चेत् किं भवति? ईकारस्य स्थाने यकारः भवति। अतः नद्यस्ति इति प्रयोगं वयं लोके कुर्मः। इदानीम् एवमेव अनुनासिकः इति उदाहरणम्। अच् प्रत्याहारे मध्ये विद्यमानवर्णाः इत्संज्ञकाः इति अन्तर्भवन्ति। तर्हि किम् अस्ति? ऋ लृक् इति सूत्रमस्ति। ऋ लृक् इत्यत्र ककारस्य इत्संज्ञा, किन्तु ककारः अपि यदि अच् प्रत्याहारे अन्तर्भवति तर्हि अच् इत्यनेन अ इ उ वर्णानां स्वरवर्णानां यथा ग्रहणम् एवं ककारस्य अपि ग्रहणं भवत्येव। यदि ककारस्य ग्रहणं भवति तर्हि इकारात् अच् वर्णे परे, अर्थात् अनुनासिकः इत्यस्मिन् उदाहरणे इकारात् ककारः अस्ति, किन्तु ककारः अच् प्रत्याहारे अन्तर्भवति। अतः इकारस्य स्थाने यकारः स्यात् इति दोषः। तेन अनुनासिकः इति रूपं न सिद्ध्यति। एवं बहवः दोषाः अन्येषु उदाहरणेषु भवितुमर्हन्ति। तस्मात् किं कर्तव्यं? प्रत्याहारेषु इतां न ग्रहणम्। इत्संज्ञकाः वर्णाः न स्वीक्रियन्ते प्रत्याहारेषु। मध्ये विद्यमानाः इत्यनेन इत्संज्ञकवर्णान् विहाय अन्ये वर्णाः एव स्वीकर्तव्याः इति उक्तं भवति। लण् प्रत्याहारे कथं रेफस्यापि ग्रहणं? किमर्थं न भवति? हयवरट् हयवरट् रेफः मध्ये अस्ति खलु, तस्य इत्संज्ञा नास्ति, अतः ग्रहणं भवति।
तत्र अनिष्टं रूपम् अनुनासि अनिष्टं रूपं किं भवति इति चर्चनीयं नास्ति। अनिष्टं रूपं भवति इति ज्ञानेन अलम्। अनिष्टं रूपं किं स्यात्, किमपि अनिष्टम् अनुनासिक्य इत्यपि स्यात्, किन्तु अनिष्टं भवति इति कारणेन हितां ग्रहणं न भवति इति प्रधानम्। यदि अनिष्टं किं रूपं किम् इति विषये बहु चर्चा पुनः तत्र अस्ति, व्याख्यानं द्रष्टुं शक्नुवन्ति। किन्तु अनिष्टं रूपं तु सिद्ध्यति, अतः हितां ग्रहणं प्रत्याहारेषु न भवति इति अयम् अंशः प्रधानः। हलन्त्यम् इति सूत्रेणापि प्रत्ययानाम् अन्त्यवर्णानाम् इत्संज्ञा किल, अतः कस्मिंश्चिदपि प्रत्याहारे तेषां ग्रहणं न भवेत्। एवं कस्मिंश्चिदपि प्रत्याहारे इत्संज्ञकवर्णानां ग्रहणं न भवति। उदाहरणार्थम् अच् इति स्वीकृतम्। अच् प्रत्याहारे केवलं न, यः कोऽपि प्रत्याहारः भवतु तत्र इत्संज्ञकवर्णानां ग्रहणं न भवति इति अर्थः लभ्यते। इदम् उदाहरणं केवलम्। अस्तु, कति प्रत्याहाराः भवितुमर्हन्ति इति प्रश्नः कृतः। अत्र अष्टाध्याय्यां 44 प्रत्याहाराः उपयुक्ताः वर्तन्ते। तेषां प्रत्याहाराणाम् उल्लेखः अग्रे व्याख्याने अपि अस्ति। दर्शनीयं पश्यन्तु। अत्र व्याख्याने अस्ति, येषाम् आसक्तिरस्ति ततः परं विवरणं पश्यन्तु। प्रत्याहाराः 44 इत्यस्ति। के प्रत्याहाराः इति सर्वेषाम् उल्लेखः अत्र वर्तते। यदि प्रश्नाः वर्तन्ते अग्रिमपाठे पृच्छन्तु। सर्वेषां 44 प्रत्याहाराणामपि उल्लेखः अस्मिन् व्याख्याने वर्तते, बालमनोरमा इत्यत्र। ततः परम् if these samnyas are needed to understand other things, why are they mentioned later in Ashtadhyayi? Which samnyas? काः संज्ञाः? प्रत्याहाराणां विषये वा? इत्संज्ञा। ओके, अष्टाध्याय्यां प्रथमाध्यायस्य प्रथमपादः द्वितीयपादः सर्वत्रापि संज्ञाः एव वर्तन्ते। एवञ्च प्रथम अध्यायः तत् संज्ञाप्रकरणम् इव अस्ति। सर्वाः संज्ञाः उक्ताः सन्ति। अतः प्रथमं अष्टाध्यायी कुत्र संज्ञानाम् उपयोगः कुत्र भवति? विधिसूत्रेषु भवति। आदौ भवति नाम विधिसूत्रेषु। विधिसूत्र मीन्स् सन्धिः भवेत् अथवा किमपि रूपसिद्धिः भवति इति रूपं साधनीयं। तत्सम्बद्धसूत्राणि विधिसूत्राणि भवन्ति। विधिसूत्रेषु संज्ञानाम् उपयोगः, इदानीम् अण् अक् इत्यादि संज्ञाः सन्ति चेदपि तेषाम् उपयोगः कुत्र? विधिसूत्रेषु। एवञ्च विधिसूत्राणि प्रधानानि अष्टाध्याय्यां। विधिसूत्राणाम् अवगमनार्थं संज्ञाः अपेक्षिताः। अतः विधिसूत्राणि आदौ न सन्ति। प्रथमाध्याये द्वितीयाध्याये कदाचित् एकं किमपि स्यात्, किन्तु सामान्यतः विधिसूत्राणि अग्रे वर्तन्ते, आदौ न वर्तन्ते। आदौ किम् अस्ति? संज्ञाः वर्तन्ते, परिभाषाः वर्तन्ते। अतः बह्व्यः संज्ञाः वर्तन्ते इति कारणात् तत्र केनचित् क्रमेण पाणिनिना निरूपितम्। अतः अष्टाध्याय्यां प्रथमपादे एव नास्ति इत्संज्ञासूत्रं, किन्तु आरम्भे सर्वाणि संज्ञासूत्राणि वर्तन्ते। विधिसूत्राणि तु तृतीयाध्यायात् परं वर्तते इति कारणात् तत्र क्लेशो नास्ति।
स्वर अनुस्वार प्रत्याहारम् इति प्रत्याहारः अस्ति वा? इति प्रत्याहारः न, अण् अक् इत्यादयः एव प्रत्याहारः। इत्संज्ञकवर्णेन अन्यः कश्चन वर्णः उक्तः चेत् सः प्रत्याहारः भवति। अतः इ इत्यादयः यद्यपि इत्यनेन बहवः गृह्यन्ते इति अग्रे उच्यते, तथापि इति प्रत्याहारः न। अस्तु, अत्र समापयामः। अत्र वाक्यं पठनीयं, वाक्यम् अग्रिमपाठेपि पठितुं शक्नुमः। एण्सन्धिः विषये अग्रे पश्यामः। एण्सन्धिविषये यच्छन्धिप्रकरणे अस्ति एव, यतः सन्धिविषये विवरणं करोमि चेत् पुनः कष्टं भवति, सर्वेषां क्लेशः स्यात्। लण् इति सूत्रे अकारः इत्संज्ञकः, यतोहि र इति तत्तु अग्रे अस्ति एव। सम्यक्, तद्विषये अग्रे वदिष्यामि, अत्र एव वर्तते वाक्यम्। अस्तु, अन्यः कोऽपि प्रश्नः प्रायः नास्ति। अस्तु तर्हि, कैन् यू प्लीज एक्सप्लेन पवर् पायिण्ट् प्रेजेण्टेशन् प्रेषयितुं शक्नोति वा? पवर् पायिण्ट् यदि वाट्सप् मध्ये सन्ति अहं शेर् कर्तुं शक्नोमि। एकं गूगल ग्रुप् निर्मातुं शक्यते वा? एवं गूगल ग्रुप् प्रायः निर्मातुं शक्यते इति भाति। एवञ्च पवर् पायिण्ट् सर्वं तत्रैव योजयितुं शक्यते। यदि चर्चाः वर्तन्ते तदा चर्चां तत्र कर्तुं शक्नुवन्ति। एवञ्च ये अवगतवन्तः ते अन्येभ्यः वक्तुं शक्नुवन्ति, तत् प्रयोजनाय भवेत्। अतः तत् करोमि। एवञ्च यदि प्रश्नाः सन्ति, पठनकाले पुनः प्रश्नाः आगच्छन्ति, तत्र योजयन्तु। अन्ये ये जानन्ति ते उत्तरं वदन्ति, तत्र चर्चा भवितुमर्हति। Please explain swasya in English. अस्तु, सर्वेषां नाम योजयामः। आङ्ग्लभाषायां किं स्वस्य इति पदम् अनुवर्तते। See, what is the meaning of swasya? Swasya means adehe. So if the adehe, if the meaning is not considered or not taken, then what will be the problem? So the adi varnasya grahanam na bhavati. Only the madhya, the letters which are in between the first letter and last letter, only they will be considered in pratyahara, not the first letter. So to consider first letter also in the pratyahara, so swasya iti padam apekshitam. You have to take the word swasya. अस्तु, लण् सूत्रस्थ अवर्णेन इत्यस्य वाक्यस्य विवरणं न कृतम्। अग्रिमपाठे कुर्मः। इतोपि त्यक्तानि सन्ति, तत् अग्रिमपाठे कुर्मः। सूत्राध्ययने सहेता, the word adi is there. See, adi is there. Adi is required to say how to form a pratyahara. Udaharanartham, if you take an pratyahara, so if the sutra doesn't tell adihi, then the question will be which letter we have to take to form a pratyahara. Antyena ita sahitaha adihi. So we have to take a group, and the first letter is adi, and it should the group should end with a it letter. So antyena ita sahitaha adihi is an. This is a samjna. Samjna of, again we need one more adi. Adehe madhyaganam. One more adi is required to explain it is a samjna of which letter. Atah ekameva padam. If only one word is there in the sutra, we can't explain everything.
So one more word is required to say it is a samnya of adi. आदेः संज्ञा भवति इति वक्तुम् इतोपि एकं पदम् अपेक्षितम् अतः स्वस्य इति पदं स्वीकृतमस्ति प्रतिज्ञा इत्यस्य अभ्युपगमः अङ्गीकारः इत्यर्थः प्रतिज्ञा इत्यस्य